राधे कृष्ण। ओम श्री गुरुभ्यो नमः। श्रीमन्नारायणीयं दशकं नंबर 72 अक्रूर आगमनम्। ट्यून् मोक्षा। कंसोत नारदगिरा व्रजवासिनं त्वाम् आकर्ण्य दीर्णहृदय सहिगान्तिनेयम् आहूय कार्मुकमगच्चलतो भवन्तम् आनेतुमेन महिनो दहिनाथशायिन् अक्रूर एष भवदङ्घ्रिपरश्चिराय त्वद्दर्शनाक्षममणाः क्षितिपालभीत्या तस्याज्ञयैव पुनरीक्षितुमुद्यतस्त्वाम् आनन्दभारमधिभूरितरं बभार सोऽयं रथेन सुकृती भवतो निवासम् गच्छन् मनोरथगणां त्वयि कार्यमानान् आस्वादयन् मुहुरपाय भयेन दैवं सम्प्रार्थयन् पतिन किञ्चिदपि व्यजानात् त्रक्ष्यामि वेदशतगीतगतिं पुमांसं स्प्रक्ष्यामि किं स्विदपि नाम परिष्वजेयम् किं वक्ष्यते सकलु मां क्वनु वीक्षितः स्यात् इत्थं निनाय स भवन्मयमेव मार्गम् भूयः क्रमादपि विशन् भवदङ्घ्रिभूतं बृन्दावनं हरविरिञ्च सुराभिवन्द्यम् आनन्दमग्न इव लग्न इव प्रमोहे किं किं दशान्तरमवापनपङ्कजाक्ष पश्यन्न वन्दत भवद्विकृतिस्थलानि पांशुष्ववेष्टत भवच्चरणाङ्कितेषु किं ब्रूमहे बहुजना हि तथापि जाता एवं तु भक्तितरला विरलाः परात्मन् सायं स गोपभवनानि भवच्चरित्र गीतामृतप्रसृतकर्णरसायनानि पश्यन् प्रमोदसरितेव किलोह्यमानो गच्छन् भवद्भवनसन्निधिमन्वयासीत् तावत् तदर्श पशुतोः विलोकलोलं भक्तोत्तमागतिमिव प्रतिपालयन्तम् भूमन् भवन्तमयमग्रजवन्तमन्तः ब्रह्मानुभूतिरससिन्धुमिवोत्वमन्तम् सायन्तनाप्लवविशेषविविक्तगात्रौ द्वौ पीतनीलरुचिराम्बरलोपनीयौ नादिप्रपञ्चधृतभूषणचारुवेषौ मन्दस्मितात्रवदनौ स युवां तदर्श दूरात् रथात् समवरुह्य नमन्तमेनम् उत्थाप्य भक्तकुलमौलिमतोपगूहन् हर्षान्विताक्षरगिरा कुशलानुयोगी पाणिं प्रगृह्य सफलोत गृहं निनेत नन्देन साकममितादरम् अर्चयित्वा तं यादवं तदुदितां निशमय्य वार्तां गोपेषु भूपतिनिदेशकथां निवेद्य नानाकथाभिरिगतेन निशामनैषीः चन्द्रागृहे किमुत चन्द्रबहागृहेनु राधागृहेनु भवने किमु मैत्रविन्दे दूतो विलम्बत इति प्रमदाभिरुच्चैः आशङ्कितो निशिमरुत्पुरनाथपायाः। श्रीहरये नमः। श्रीहरये नमः। श्रीहरये नमः। सर्वत्र गोविन्दनाम संकीर्तनं गोविन्द गोविन्द। राधे कृष्ण।